ஓம் நமோ நாராயணாய நமக தசதம் கேசி வதம் மோ நாராய நமகாயத்தோராவது கேசிவதம் யேசுபிநாபகேசி கேசீலபோஜேசிஷ்டு மாராப் சிந்துஜ வாஜிப वदामे स कदो विदुसैः नादे समुत्तेजित सर्वलोक भवद्विलोकावधि कोपवाणीं भ्रमत्य बाबपुनरापदद्वां दास्याद्विदाङ्ग्रे स्तव दास्य ये स किसे भवसोऽपिनामपादम् स्वेनाभिषक्यं तदि दीपमोघात् प्रवञ्जयन्नस्य पुराञ्जलं त्रात् अमुञ्जसि सेवितदूरदूरं मोचिते यदि न क्रोधोऽस्मनाकादिदमातृद स्वाम् द्वं वाकदण्डे कृतदीशभाण्डं यदा तस्य ृद्धृत स्वसनो गदासु सद्दिभवन्नप्ययमैक्यमागात् आलम्पमात्रेण बसोऽसुराणां प्रसादके नूत्न इवास्वमेदे स्वमेधे हृदे द्वयादर्षवसात् सुरेन्द्रा त्वां केशव नामधेयं संसायदे सौर्यसुधमुक्त्वा ृत्य वासा प्राप्तेन केशिशभनावसाने त्रिनारदेन द्वमबिष्टु कदापि को भैः <गदाविकोवे> सकनान्दे निलायनक्रीडनलोलुभं त्वां मया द्मज प्राभदुरन्धमाय व्योमाभिदो व्योम सरोवरोधि ससोरबालायुधवल्लवेषु सोरायुधो को बिशुं वसुंस पुगा सु धृत्वापि द्वया स भूत्वा परिमच्चिदोऽभूत् एवं विदैः साद्भुतखेलिवेदैः आनन्दमूर्छा मधुलाम्रजस्य पदे पदे नूदनयन्नसीमम् భారాత్మరు బిందనే సభాయా నారాయణ ఐల గురు భగవన్ నమస్తే సర్వత్ర గోవిందనామ సంగీర్తనం గోవిందోవింద్రీహరే నమ